नमस्ते मम नाम अदितिः अहमद्य पञ्चतन्त्रस्य लब्धप्रणाशतन्त्रे विद्यमानं विदेशगतसारमेयकथां कथयामि कथायाः परिचयश्लोकः एवमस्ति सुभिक्षाणि विचित्राणि शिथिलाः पौरयोषितः एको दोषो विदेशस्य स्वजातिर्यद्विरुध्यते अस्ति कस्मिंश्चित् अधिष्ठाने चित्राङ्गो नाम सारमेयः तत्र च चिरकालं दुर्भिक्षं पतितम् अन्नाभावात् सारमेयादयः विनाशकालं प्राप्तवन्तः अथ चित्राः क्षुत्क्षामकण्ठः देशान्तरं गतः तत्र च कस्मिंश्चित् गृहे आहारपदार्थानां रक्षणे गृहिणी अनवधाना उदासीना च चित्राङ्गः प्रतिदिनं तद्गृहं प्रविश्य विविधानि अन्नानि भक्षयित्वा तृप्तः भवति किन्तु गृहात् निर्गमनसमये विदेशस्य शुनकाः तं परिवार्य तस्य सर्वाङ्गान् दंष्ट्राभिः विदारयन्ति ततस्तेन चिन्तितम् अहो वरं स्वदेशः यत्र दुर्भिक्षोऽपि सुखेन स्थीयते न च कोऽपि युद्धं करोति तदेवं स्वनगरं व्रजामि इति अवधार्य स्वस्थानं प्रति जगाम असौ देशान्तरात् समायातः स्वजनैः पृष्टः भोः चित्राङ्ग कथय अस्माकं देशान्तरवार्तां कीदृग्देशः कः आहारः कश्च व्यवहारः तत्र सा आह किं कथ्यते विदेशस्य स्वरूपविषये सुभिक्षाणि विचित्राणि शिथिलाः पौरयोषितः एको दोषो विदेशस्य स्वजातिर्यद्विरुध्यते धन्यवादः